श्रीहनुमानस्तोत्रम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितम् वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनं सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणम् फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितम् सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं
दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितम् वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नि यः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरं सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितम् वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः
सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्रसर्ववंशनाशकम् रघूत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघूत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभम् लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः
कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः। प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं। नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम्। इमं स्तवं कुजेह्नि यः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः। प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह। नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम्। वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरं सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न। भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न। इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं
विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियम् दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकम् विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नि यः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकम् सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनं सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकम् विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां
निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितम् वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितम् सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकम् विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं
लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं
समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितम् वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितम् सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकम् विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितम् वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकम् सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ
कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्रसर्ववंशनाशकम् रघूत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघूत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभम् लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरं सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत्
विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नि यः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरं सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं
विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नि यः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनं सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नि यः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः
सत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितम् वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न भजे समीरनन्दनं सुभक्तिचेतरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितम् सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नि यः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् सुशङ्कितं सुकण्ठभुक्तवान् हि योहितं
वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न। भजे समीरनन्दनं सुभक्तिचेत्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचस्त्वमासु धैर्यमाश्रयात्र वो भयं कदापि न। इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपसं तदा स रामदूत आश्रयः। सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ। कृतौ हि कोशलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम्। सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथसेवकं समस्तनीतिमार्गगम्। प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोतु स्वकार्यसाधकः प्रभुः। प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं। रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं। विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम्। नभस्त्वदात्मजेन भास्वता त्वया कृता महा सहायता यया द्वयोर्हितं ह्यभूत् स्वकृत्यतः। सुकण्ठयापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम्। इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः। प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह। नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम्।